आस्तां तावदीयं प्रसूति समये दुर्वारशूलव्यथा नैरुच्यं तनुशोषणं मलमयी शय्या च सांवत्सरी एकस्यापि न गर्भभारभरणक्लेशस्य यस्याक्षमो दातुं निष्कृतिम् उन्नतोऽपि तनयस्तस्यै जनन्यै नमः। अनाद्यन्तमाद्यं परं तत्त्वमर्थं चिदाकारमेकं तुरीयं त्वमेयं हरिब्रह्ममृग्यं परब्रह्मरूपं मनोवागतीतं महच्चैवमीडे स्वशक्त्यादिशक्त्यन्तसिंहासनस्थं मनोहारि सर्वाङ्गरत्नादिभूषं जडाहिन्दुगङ्गास्तिशस्यर्कमौलि परं शक्तिमित्रं नमः पञ्चवक्त्रम् परं शक्तिमित्रं नमः पञ्चवक्त्रम् परं शक्तिमित्रं नमः पञ्चवक्त्रम्। नमस्ते नमस्ते जगन्नाथ विष्णु नमस्ते नमस्ते गदाचक्रपाणे नमस्ते नमस्ते प्रपन्नातिहारिं समस्तावराधं क्षमस्वाखिलेशम्। मुखे चन्द्रहासं नखे चन्द्रभासं करे चारुचक्रं सुरेशाभिवन्द्यम् भुजङ्गे शयानं भजे पद्मनाभं हरेरन्यदैवं न मन्ये न मन्ये हरेरन्यदैवं न मन्ये